यस्य वो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संसरणातुं सां सर्वतो जयमङ्गलो शुक्लाम्बरधरं विष्टं शशवर्णं चतुर्भुजा प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये सदैव लग्नं सुदनन्तदेव पाराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेङ्ग्रियकं स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो तनुद्धरः तत्र श्रीविजयो भूति ध्रुवानीतिर्मतिर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमयं मृत्युं व्रजामि शरणं हरव सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलो येषां हृदिस्थो भगवान् मङ्गलागतं बर्हि रावस्तेषां जगिस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूये सर्वार्थसाधके शरण्ये त्र्यम्बके